अस्य श्रीलितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवताऋषयः अनुष्टुप्छन्दः श्रीललितापरमेश्वरी देवता श्रीमद्वाग्भवकूटेति बीजम् मध्यकूटेति शक्तिः शक्तिकूटेति कीलकम् महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलावाप्त्यर्थे पारायणे विनियोगः ध्यानम् सिन्धूरारुणविग्रहाम् द्रणयनाम् माणिक्यमौलि स्फुरत् तारानायकशेखराम् स्मितमुखी मापीनवक्षोरुहा पाणिभ्या मलिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रति सौम्यां सौम्याम् रत्नघटस्थरक्तचरणाम् ध्यायेत्परामम्बिका ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यत उद्यद्भानुसहस्राभाजुदुर्बाहुसमन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वल मनोरूपेक्षुकोदण्डापञ्चदन्मात्रसायक निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डल चम्पकाशोकपुन्नाकसौगन्धिगलसत्कजा कुरुविन्दमनिश्रेणीकनत्कोटीरमण्डित अष्टमीचन्द्रबिभ्राजदलिकस्थलशोभित मुखचन्द्रकलङ्काभमृगनाभिविशेषक वदनस्मर माङ्गल्यगृहतो रणचिल्लिक वक्त्रलक्ष्मीपरीवाहचलन्मी नाभलोचन नवचम्पकपुष्पाभनासादण्डविराजित ताराकान्ति तिरस्कारिनासाभरणभासुर कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहर ताटङ्कयुगलीभूततपनोडुपमण्डल पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकारद्विजवन्दिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्धरा निजसल्लापमाधुर्यविनिर्भर्त्सितगच्छबी मन्दस्मितप्रभापूरमज्जत्कामेशमानस अनाकलितसादृश्यचुबुक कामेशबद्ध माङ्गल्यसूत्रशोभितकन्धर कनकाङ्गदकेयूरकमनीयभुजान्वित रत्नग्रीवेयचिन्ता कलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमालिलताफलकुचद्वयी लक्षरोमलताधारता समुन्नेयमध्यमा अरुणारुणकौसुम्भवस्त्रभा स्वत्कटीतटी रत्नकिङ्गिणि कारम्यरशनादमभूषित कामेशज्ञातसौभाग्यमार्दवोर्द्वयान्वित माणिक्यमुकुटाकारजानुद्वयविराजित इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्घिका गूढगुल्फा कूर्मपृष्ठजयिष्णुप्रपदान्वित नखदीधिति सञ्छन्ननमज्जनतमोगुण पदद्वयप्रभाजालपराकृतसरोरुह सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुज मरालीमन्दगमनामहालावन्यशेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषित शिवकामेश्वराङ्कस्था शिवास्वाधीनवल्लभ सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनाजिका चिन्तामणिग्रहान्तस्था पञ्चब्रह्मासनस्थिता संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनि देवऋषिगणसङ्घातस्तूयमानात्मवैभव भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करीसमारूढसिन्दुरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरधारूढसर्वायुधपरिष्कृता गेयचक्ररथारूढमन्त्रिणी परिसेविता किरिचक्ररथारूढदण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्निप्राकारमध्यगा भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता नित्यापराक्रमाटोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्तबालाविक्रमनन्दिता मन्त्रिण्यं वा विरचितविषङ्गवधतोषिता विशुक्रप्राणहरणवाराही वीर्यनन्दिता कामेश्वरमुखालोककल्पितश्रीगणेश्वर का महागणेशनिर्भिन्नविघ्नयन्द्रप्रहर्षित भण्डासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलिनखोत्पन्ननारायणदशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्धसभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्राजिदेव संस्तुत वैभव हरनेसंदमसवनौषधी श्रीमद्वाग्भवूटस्वूप मुखपंगज कंठाधक्कटिपर्यत मध्यकूटस्वू शक्तिकूटकतापन्नक्यधोभागधधारिणी मूलमंत्रात्का मूलकूट कुलसंकेतपालिनी कुलाङ्गना कुलान्तस्था कौलिनि कुलयोगिनि अकुलासमयान्तस्था समयाचार तत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनि मणिपूरान्तरुदिता विष्णुग्रन्थिबिभेदिनि आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनि सहस्राराम्बुजारूढा सुधासाराभिवर्षिणि तडिल्लदासमरुचिषट्चक्रोपरिसंस्थिता महाशक्तिः कुण्डलिनी विशतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयाभः शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानन शातोदरी शान्तिमती निराधारा निरञ्जन निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्च निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या अनिरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वर नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा मोहनाशिनी क्रोधशमनी ममता लोभनाशिनी निष्पा पापनाशिनी निर्भवा भवनाशिनी निशया निराबाधा निर्भेदा भेदनाशिनी निर्नाश मृत्युमधनी निष्क्रिया निष्पीग्रह निस्तुला चिकुरा निरपाय निरया दुर्लभा दुर्गमा दुर्गा दुख सुखप्रदा दुष्टदूरादुराचारशमनी दोषवर्जिता सर्वज्ञासान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मिडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारधिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महादन्द्रा महामन्द्रा महायन्द्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डवसाक्षिणी महाकामेशमहिषी महात्रिपुरसुन्दरी चुष्ट्युपचाराढ़ चुष्टिकलामयी महाचुष्टिकोटिगिनी गणसेता मनो विद्या चंद्र विद्या चंद्रमंडल मध्यगा चारुपुहासा चारु चारुचंद्रकलाधरा चरा चराचर जगन्नाथ चक्रराज निकेतन पार्वती पद्मनयना पद्म पंच प्रेता सना सीना चिन्मयी परमानन्दा विज्ञानघनरूपिणी ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरिणी स्वबन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्थाविवर्जित सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पञ्चकृत्यपरायण भानुमण्डलमध्यस्था भैरवी भगवालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेष निमिषोत्पन्नविपन्नभुवनावलिः सहस्रशीर्षवदना सहस्राक्षि सहस्रपाद आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्यापुण्यफलप्रद श्रुतिसीमन्दसिन्दूरी कृतपादाब्जधूलिका

रमाराकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरीराक्षसघ्नी रामारमणलम्बटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगति कन्दा करुणारससागरा कलावती कलालापाकान्ताकादम्बरीप्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्रिवेदजननि विष्णुमायाविलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृताशेषपाषण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्तसमाह्लादनचन्द्रिका तरुणीतापसाराध्यातनुमध्यातमोभह चितिस्तत्पदलक्ष्यार्थाचिदेकरसरूपिणी स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्दधिः पराप्रत्यक्षितिरूपा पश्यन्ती परदेवत मध्यमा वैखरीरूपा भक्तमानसहंसिक कामेश्वरप्राणनाडीकृतज्ञा कामपूजित शृङ्गाररसम्पूर्णा जया जालन्धरस्थिता ओड्यानपीठनिलयाविन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणदर्पिता सद्यः प्रसादिनि विश्वसाक्षिणि साक्षिवर्जिता षडङ्गदेवतायुक्ता षाद्गुण्यपरिपूरिता नित्यक्लिन्नानिरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणि प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी अव्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्याविद्या स्वरूपिणी महाकामेश नयन कुमुदाह्लादकौमुदी भक्तहार्दतमो भेदभानुमद्भानुसन्धतिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशामनोवाचामगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिस्सन्ध्या द्विजवृन्दनिषेविता तत्त्वासनादत्पमयी पञ्चकोशान्तरस्थिता निःसीमहिमा नित्ययौवना मदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्बेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी యాకౌల కులకుండాలయా కౌలమాగ తరసేవితనాథాంబా తుష్టి పుష్ిర్మతిధృతి శాంతిస్వస్తిమతి కాంతర్నందిని విఘ్ననాశిని తేజోవతి త్రీనయనంసిని సుముఖీ నలిని శుభ్రూ శోభనా సురణి కాళకంఠీకాందిమతి క్షోభిణీ సూక్ష్మూపిణీ वज्रेश्वरी वामदेवी वयोवस्था विवर्जित सिद्धेश्वरी सिद्धविद्या सिद्धविद्यासिद्धमादा यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरण वदनैकसमन्विता पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामाभावदनद्वया दंष्टोज्वलाक्षमालादिधरारुधिरसंस्थिता कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया महावीरेन्द्रवरदाराकिन्यम् वा स्वरूपिणी मणिपूराब्जनिलयावदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मां सनिष्ठा गुडान्न प्रीतमानस समस्तभक्तसुखदालाकिन्यम् वा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्र मनोहर शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठामधुप्रीता वह्निन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थिसंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गूदनासक्तचित्ता साकिन्यं वा स्वरूपिणी आज्ञा आजा निलया शुक्लर्ण षडानन मज्जा संस्थासवती मुख्यशक्ति सन्वित हरिद्राइकरसिकाकिधारिणी सहस्रदल पद्मर्णोपशोभित सर्व सर्वायुधरा शुक्ल संस्थिता सर्वो मुखी सर्वोदन प्रीतचित्तायाकि वास्वणी स्वाहा स्वधाम धर्मेधा श्रुति स्मृतिरुत्तम पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तन पुलोमजार्चिता बन्धमोजनी वन्धुरालक विमर्शरूपिणि विद्यावेदादिजगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्याचिन्त्यरूपा कलिकल्मशनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षीमोहिनी मुख्या मृडानि मित्ररूपिणी नित्यतृप्ता भक्तिनिधिर्नियन्द्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृगावर्णरूपिणी महाकैलासनिलया मृणालमृदुदोर्लदा महनीयादया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका भूतकमला कोटिसेविता कटाक्षकिङ्करीभूतकमला कोटिसेवित शिरस्थिदाचन्द्रनिभालस्थेन्द्रधनुप्रभा हृदयस्थारविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दा दक्षयज्ञविनाशिनी दरान्दोलितदीर्घाक्षीदरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधर्गो माता गुहजन्मभूः देवेशीदण्डनीतिस्था दहराकाशरूपिणि प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजित कलात्मिकाकला नाथा काव्यालापविनोदिनि सचामररमावाणी सव्यदक्षिणसेवित आदिशक्तिरमेयात्मा परमापावनाकृतिः अनेककोटिब्रह्माण्डजननि दिव्यविग्रह क्लीङ्कारी केवल गुह्या कैवल्यपददायिनी के त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चित उमाशैलेन्द्रतनया गौरीगन्धर्वसेवित वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रह सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विज्ञात्रिवेद्यवर्जिता योगिनी योगदा योग्या योगानन्दायुगन्धरा इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजाजयित्री लोकयात्राविधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुदा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दाऽऽवलिप्रिया भाषारूपा बृहत्सेना भावा भावाभावविवर्जिता शुभकरी शोभना सुलभागतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठनिवेशदनिजाश्रिता राज्यलक्ष्मीः कोशनाथा चतुरङ्गवलेश्वरी साम्राज्यदायिनी दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी देशकालापरिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशुभपतिव्रता सम्प्रदायेश्वरी सा द्विगुरुमण्डलरूपिणी कुलोत्तीर्णाभगाराध्या मायामधुमधीमहि कणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदाजिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्यानटेश्वरी मिथ्याजगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रियालयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारन्यदवानला दौर्भाग्यतूलवातूलाजराध्वान्तरविप्रभा भाग्याभ्यचन्द्रिका भक्तचित्तकेकि घना घन महेश्वरी महाकाली महाग्रासा महाशन अपर्णाचिका चण्डमुण्डासुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदा त्रिसुभगात्र्यम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवदी द्युदिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटलीकुसुमप्रिया महती मेरुनिलया मन्दारकुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपापरा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराध्यामन्त्रिणी न्यस्तराज्यधूः त्रिपुरेशी जयत्सेनानिस्त्रीगुण्यापरापरा सत्यज्ञानानन्दरूपा सामरस्यपरायण कबर्दिनी कलामाला कामधुक्कामरूपिणी कलानिभिक्काव्यकला रसज्ञा रससेवधिः पुष्टापुरातनापूज्य पुष्करा पुष्करेक्षण परञ्ज्योतिः परं धाम परमाणुः परात्पर पाशहस्ता पाशहन्त्री परमन्द्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणीश्वरी प्राणदात्रीपञ्चाशत्पीठरूपिणि विशृङ्खला विविक्तस्था विरमाताभियत्प्रसूः मुकुन्दा मुक्तिनिलयामूलविग्रहरूपिणी भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी छन्दःसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धामवैभवा वर्णरूपिणी जन्ममृत्युजरातप्तजनविश्रान्तिदायिनी सर्वोपनिषदुद्घुष्टा शान्त्यतिदकलात्मिका गम्भीरागगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठाकान्ताकान्तार्धविग्रह कार्यकारणनिर्मुक्ता कामकेलितरङ्गित कनत्कनकताटङ्का लीलाविग्रहधारिणी अजाक्षयमिनिर्मुक्ता मुग्धाक्षिप्रसादिनि अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयित्रिवर्गनिलया त्रिस्थात्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधा श्रुतिः संसारभङ्गनिर्मग्नसमुद्धरणपण्डिता यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्ष धनधान्यविवर्धिनि विप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिलयाकूटस्थाकुलरूपिणी वीरगोष्ठीप्रिया वीरानैष्कर्म्या नादरूपिणी विज्ञानकलनाकल्या विदग्धा वैन्दवासन तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणि सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणि स्वस्था स्वभावमधुरा धीराधीरसमर्चिता अधेर चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदातुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्यादरस्मेरमुखाम्बुजा कौलिनी केवला नर्घ्यकैवल्यपददायिनी स्तोत्रप्रियास्तुतिमती श्रुतिसंस्तुतवैभव मनस्विनी मा नवति महेशी मङ्गलाकृतिः विश्वमादा जगद्धात्री विशालाक्षि विरागिणी प्रगल्भापरमोदारा परामोदा मनोमयी व्योमकेशी विमानस्थावज्रिणि वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतपञ्च अधिशाजिनी पञ्चमी पञ्च भूतेशि शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरसुधा धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुककुसुमप्रख्या बाला लीला विनोदिनी सुमंगली सुखक सुवासीनी सुवासीन्यर्चना प्रीता शोभना शुद्धमानस संतुष्टा पूर्वजा पुरांबि दश मुद्रा साराध्याशंकमुद्रा जानगम्याेय यस्विणी योनिमुद्राखंडेशी त्रिगुणंबा त्रिकोण अनघाद्भुतचारितावांचिताथ प्रदाय अभ्यासादिशयज्ञाता शरध्वातीतरूपिणी अव्याजकरुणा आबालगोपविदिता सर्वानुल्लङ्घ्यशासन श्रीचक्रराजनिलया श्रीमत्तिपुरसुन्दरी श्रीशिवा ललिताम्बिका एवं श्री ललिता ॐ सिन्दूरारुणविग्रहां दृढयनां माणिक्यमौलिस्फुरद् तारानायकशेखरां स्मितमुखी मापीनभक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रती सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिका